ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಕೃಷ್ಣಾಯ ಯಾದವೇಂದ್ರಾಯ ಜ್ಞಾನಮುದ್ರಾಯ ಯೋಗಿನೇ ನಾಥಾಯ ರುಕ್ಮಿಣೀಶಾಯ ನಮೋ ವೇದಾಂತ ವೇದಿನೇ. ಅತ್ರ ಉಪಸ್ಥಿತಾನ್ ಪೂಜ್ಯಾನ್ ಪ್ರಣಮ್ಯ ಮದೀಯಂ ವಿಷಯಮಧಿಕೃತ್ಯ ಕಿಂಚಿತ್ ಪ್ರಸ್ತೌಮಿ. ತತ್ರ ಲಿಂಗರ್ಥವಿಚಾರಃ मह्यं प्रदत्तः अस्ति. तत्र लिङ्गर्थविचारः इत्युक्ते तस्य अत्र प्रसक्तिः कथम् इति किञ्चित् निरूप्य अग्रे विषयं निरूपयामि. तत्र ईश्वरसाधनार्थं प्रवृत्तः उदयनाचार्यः. तत्र कार्यायोजनधृत्यादेः पदात् प्रत्ययतश्रुतेः इत्यादौ तत्र प्रत्ययतः इति यदस्ति तन्निरूपणावसरे अयं विषयः आगच्छति. प्रत्ययो नाम लिङ्गादिः, लिङ्गतव्यादिः प्रत्ययः अस्ति. वेदे विद्यमानः यः लिङ् प्रत्ययः अस्ति सः ईश्वरं साधयति इति उदयनाचार्यस्य आशयः अस्ति. यतः तत्र आचार्यरेव उक्तरीत्या ग्रन्थक्रमेण वक्तव्यमिति नियमो नास्ति इति कृत्वा सारांशरूपेण इदानीं निरूपयामि. आचार्याः मयि अत्यन्तं वत्सलाः. तैः उक्तरीत्या मह्यं तु वाक्यानि न कण्ठस्थीकृतानि, परन्तु विषयं प्रस्तौमि तावदेव. तत्र एवमस्ति, वक्त्रभिप्रायः लिङ्गर्थः इति उदयनाचार्यस्य मतं. तत्र तस्य निर्भरः कुतः इत्युक्तौ तत्र युक्तियुक्तत्वमस्ति इत्यादिकम् अन्यत्. परन्तु इदानीम् ईश्वरसाधने प्रवृत्तः उदयनाचार्यः, तत्र तस्य उपयोगः अत्यन्तम् आवश्यकः अस्ति. यतः वेदे विद्यमानः यः लिङ् सः यदा वक्त्रभिप्रायं वक्ति तदा वक्ता कः इति प्रश्नः भवति. अन्यस्य त्वभावात् सः ईश्वरः इत्यत्र पर्यवसानं भवति इति एवम् ईश्वरसिद्धिः तस्य अभिप्रेता अस्ति. तत्र प्रसिद्धा पङ्क्तिः तस्य तथा न श्रुतिकुमार्याः पुंयोगे मानं विधिः. तत्र श्रुतिकुमार्याः पुंयोगे मानं पुरुषश्च ईश्वरः इति प्रसिद्धः तस्य वचनविशेषः. तत्र निगमनार्थं सम्भाविताः पक्षाः निराक्रियन्ते उदयनाचार्येण. तत्र कः विध्यर्थः? विधिः नाम प्रत्ययः विधिशब्देन यदि गृह्यते तदा लिङ् प्रत्ययस्य अर्थः कः? विधिशब्देन सर्वैरपि व्यवह्रियतां नाम स एव विधिः कः इति प्रश्नः भवति. तत्र चत्वारः पक्षाः उदयनाचार्यैः स्वीकृताः सन्ति. कर्तृधर्मः इति एकः पक्षः, कर्मधर्मः इति अपरः पक्षः, करणधर्मः, नियोक्तृधर्मः इति. नियोक्तृधर्मः इत्ययं पक्ष एव उदयनाचार्यस्य चतुर्थः पक्षः भवति. तत्र आद्यपक्षत्रयं. तत्र कर्तृधर्मः इत्युक्तौ कर्ता यः कश्चन पुरुषः भवति, यागकर्ता पुरुषः स्वीक्रियताम्. तत्र यागकर्तरि पुरुषे यः कश्चन धर्मः नाम इच्छा स्वीक्रियताम्. इदानीं यत्नो वा, तत्र क्रमेण तेषां पक्षाणां निराकरणं. तत्र यत्नः भावनापदाभिधेयः भवति. सः यदि लिङ्गर्थः इति स्वीक्रियते तर्हि लकारान्तरादस्य विशेषः कः इति प्रश्नः भवति. तत्र एवं शङ्का क्रियते, कालविशेष कालत्रयमध्ये कश्चन कालः तत्र उपसर्जनीभूय भासते लकारान्तरेषु. अत्र नास्ति. कालत्रय अपरामृष्टा भावना लिङ्गर्थः इति प्रथमतः पक्षं स्वीकरोति उदयनाचार्यः. परन्तु सः पक्षः न समीचीनः. सः विध्यर्थो न भवितुमर्हति. कुतः इत्युक्तौ तत्र चत्वारः पञ्च वा क्रमशः उच्यन्ते पक्षाः. तत्र अन्तिमः पक्षः एव प्रधानः. कः इत्युक्ते यागयत्नवान् पुरुषः इति यदा उच्यते, अथवा यागयत्नवान् इत्येव यदा उच्यते, तेन कस्यचन पुरुषस्य श्रोतुः प्रवृत्तिर्भवति वा? न भवति. परन्तु यागं कुर्यादित्युक्ते तु प्रवृत्तिर्भवति. तेन कश्चन विशेषः तत्र लिङ्गा अभिधेयः स्यात्. कालत्रय अपरामर्शमात्रेण भावनाभिधानमात्रेण भवतु. तत्र
विधित्वं नास्ति तत्र आशीः लिङ् इति स्वीक्रियते तत्र किञ्चिदिव अस्ति तत्रापि क्वचित् कालविशेषः वक्तुं शक्यते यतः आशीर्वादः यदा क्रियते तदा भविष्यत्काले एवं भवतु इत्येवं रीत्या सत्यं विधिलिङ्ग् अपि भविष्यत्वं न प्रतीयते भवतु भवतु तर्हि सत्यं परन्तु तत्र आशिषिलिङ्गि तथा कालत्रय अपरामृष्टः कश्चन अर्थः भासतां नाम परन्तु लिङि तथा अर्थः स्वीकर्तुं शक्यते वा इत्येव विचारः इदानीं लट् लकारस्थले तु वर्तमानकालविशिष्टा भावना लङ् स्थले भूतकालेति विशेषः कश्चन भवति यतः आशीः इति शब्देन यदुच्यते तत् आशीः अधिकं तत्र भासते इति कृत्वा तत्र विशेषः भवति भवितुमर्हति कालत्रय अपरामर्शांशः समानः इत्यङ्गीक्रियते आशीरूपार्थविशेषः तत्र भासते इति कृत्वा आख्यातेन भासेतैव खलु अन्यथा विशेष एव न स्यात् आचार्योक्तरीत्या एवं सत्यं अत्र तु केवलम् एष एव अर्थः अत्र तु लिङि केवलं कालत्रय अपरामृष्टा भावनैव तदेव सत्यम् अत्र लिङ् इति शब्दः वर्तते किल प्रसङ्गात् तत्र तु स्त्रीलिङ्गे प्रयुक्तः अयं शब्दः उदयनाचार्येण तथा प्रयुज्यते लिङ् लाक्षणिकी इति अत्र आचार्यैः अधष्टिप्पण्याम् उल्लिखितमस्ति मया दृष्टं ह्यः प्राचीनैः तथा क्रियते अस्तु नाम एवञ्च लिङ्गः एवमर्थः स्वीकर्तुं शक्यते वा यागयत्नवान् इत्येतावदेव तत्र विशेषः का भवति इत्युक्तौ उद्देश्यस्य तथा एवं कर्तृगतसङ्ख्यायाश्च उल्लेखः अस्ति पूर्वं यत्नः इत्येव यदि उच्यते कस्य यत्नः किं विषयकः यत्नः इत्यादिकं नोल्लिखितमिति कृत्वा तत्र प्रवृत्तिः न भवति इति वक्तुं शक्येतापि यागयत्नवान् इति यदा उच्यते तदा यागस्य तत्र यागस्य तत्र विषयत्वेन प्रयत्नविषयत्वेन उल्लेखः अस्ति यत्नवान् इत्यनेन कर्तुः उल्लेखः अस्ति कर्तृगतसङ्ख्यायाश्च उल्लेखः अस्ति परन्तु तत् श्रवणेन कोऽपि न प्रवर्तते तस्मात् लिङि कश्चन विशेषः अस्ति यतः प्रवर्तते तेन लिङा तया लिङा आचार्योक्ति सत्यं सत्यम् आकाङ्क्षा कुतो नास्ति इत्येव वक्तव्यं भवति भवताम् अभिप्रायः एवं स्यात् घटः कर्मत्वम् आनयनं कृतिः इत्यनेन शाब्दबोधो न जायते परन्तु तस्य घटः कर्मत्वम् आनयनं कृतिः इति वाक्यात् आचार्य तदेव मम विवक्षितमासीत् यागं कुर्वीत अथवा यागं कुर्यात् इति यद्वाक्यमस्ति तेन वाक्येन कथं शाब्दबोधः उत्पद्यते यत्नार्थकत्वपक्षे कालत्रय अपरामृष्ट यत्नार्थकत्वपक्षे कथं शाब्दबोधो जायते तथैव शाब्दबोधः यागयत्नवान् इत्यनेनापि जायते इत्यनुभवसिद्धं तत्र तु भवतामपि विप्रतिपत्तिर्नास्ति यद् आकाङ्क्षा न स्यात् तर्हि तादृशशाब्दबोधोऽपि न स्यात् तस्मात् भवतु संसर्गे भेदः भवति भवतु नाम तदेव कुतः इति प्रश्नः इदानीं अर्थविशेषबोधाभावे कुतः वैलक्षण्यमिति इदानीं शाब्द तत्र मम अभिप्रायं यतते करोति इत्यनयोः एकार्थकत्वेपि आकाङ्क्षावैचित्र्यात् तत्र कुत्रचित् सकर्मकत्वं कुत्रचित् अकर्मकत्वं स्वीक्रियते किल तद्वत् अस्य प्रश्नः वर्तते तत्र कुर्वीत यजेत इत्युक्तौ प्रवर्तते यजति इत्युक्तौ न प्रवर्तते यजते इत्युक्तौ न प्रवर्तते अर्थे समानेपि इति भवता उच्यते परन्तु प्रवर्तकत्वं नाम किं भवति चेत् प्रवृत्तिहेतुभूतार्थ वाचकत्वं प्रतिपादकत्वं प्रवर्तकत्वं शब्दस्य सत्यं प्रवृत्तिहेतुभूतः कश्चन अर्थः अन्य लकारापेक्षया अत्र न यदि प्रतिपाद्यते तर्हि कथं प्रवृत्तिर्भवति
एवं वदामि वदामि तत्र वदामि तत्र अङ्गीक्रियते इत्येव उत्तरं भवति तत्र तस्य प्रसङ्गात् आगतं तत्र इदानीमेव वदामि अनन्तरं तु तत् कालातीतं भवति वक्तृभिप्रायः इदानीं वक्ता कश्चन ममाभिप्रेतम् इति यः वदति इदानीं दृष्टान्तमेव स्वीकृत्य यागः त्वत्कर्तृकत्वेन मदिष्टः इति पिता पुत्रं प्रति प्रयुङ्क्ते तादृशस्थले अभिप्रायो नाम इच्छाविशेष एव इति याकाचन इति नास्ति तत्र पूर्वं तत्र विशेषणादिप्रक्षेपः आवश्यकः अस्ति अत एव यागविषयक कृतिः त्वत्कर्तृक मदिष्टा इति पुत्रः पिता पुत्रं प्रति वदति तादृशस्थले तु यथा यागं कुर्यादिति पितृवाक्येन प्रवर्तते पुत्रः तद्वदेव अत्रापि प्रवर्तते एव यतः अत्र व्याप्ति अनुसन्धानमूलिकैव प्रवृत्तिः इति उदयनाचार्यस्य मतमस्ति यतः भोजनादिकं दृष्टान्तीकृत्य तेन तथैव प्रदर्शितं यः यस्य आप्तः तेन यदिष्यते तत् तस्य इष्टसाधनमिति बोधेनैव प्रवृत्तिः इति तस्य अस्ति सुधाकरस्य मतं भाटरस्यकारस्य मतं एवं रीत्या तेन प्रवृत्तिर्भवत्येव इति तस्य मतमस्ति इष्टापत्तिः इत्येव अस्ति आनुभविकी खलु यतः इष्टसाधनत्वज्ञाने पर्यवस्यति इष्टसाधनत्वज्ञानं तत्र प्रवर्तकम् इति स्वीकरोति सः उदयनाचार्यः परन्तु तस्य लिङ्गर्थत्वं तावत् निराकरोति तावदेव तत्र व्यत्यासः अस्ति यतः इष्टसाधनम् इत्यत्रापि प्रसङ्गादिष्टसाधनत्वम् आगतम् इति कृत्वा तदेव वदामि इष्टसाधनत्वम् इति यदा इदम् इष्टसाधनं यागः इष्टसाधनम् इत्युक्ते कश्चन प्रवर्तते वा न प्रवर्तते कुतः इति पुनः प्रश्नः भवति तत्र यागः इष्टसाधनम् इत्येव यदा उच्यते तदा प्रवृत्तिर्न भवति इत्येव सः अङ्गीकरोति श्लोकं न स्मरामि अहं श्लोकः न कण्ठस्थीकृतः मया तत्तु इष्यते एव इष्टसाधनम् इति तत्र इष्टसाधनत्वमेव कुतः इति तत्र इष्टसाधनत्वपक्षनिराकरणार्थम् अत्यन्तं प्रधानः अयं वाक्यविशेषः तेन स्वीकृतः अस्ति दारुमथनेन अग्निः जायते तत्र अग्निकामः दारुमत्नीयात् इति वाक्यमस्ति कुतः इति पृष्टे तत्र यदि लिङ्गैव इष्टसाधनत्वं ज्ञातं स्यात् तर्हि व्याख्याने पुनः तत्र कुतः इति प्रश्ने कृते तत्र उत्तरत्वेन अग्निसाधनत्वात् इति मथनस्य अग्निसाधनत्वात् इति नोच्येत उच्यते च तस्मात् न तत् लिङ्गर्थः इति तस्य आशयः अस्ति परन्तु अन्यथा तु अयं यदि दोषः न स्यात् तर्हि स्वीकरोत्येव सः इष्टसाधनत्वस्य लिङ्गर्थत्वं सन्ध्यावन्दनम् इतिवत् अयं विषयः मीमांसाग्रन्थेषु सन्ध्यावन्दनं मदिष्टता एवञ्च भवता परीक्षा लिखिता किल ते तथा अग्निकामः इति पूर्वमस्ति अग्निकामः इत्यस्ति अनन्तरञ्च मत्नीयात् इत्यस्ति भवति इदानीम् अनुभूयते खलु अग्निकामः दारुमत्नीयात् इत्यस्ति तदा अग्निकामः यः अस्ति अग्निकामः नाम इदानीं बहुव्रीहि न अग्निविषयकः कामः इत्येव इच्छाविशेषः सः इदानीं मदीयवाक्ये व्याख्यानं क्रियमाणमस्ति यः अग्निकामः अस्ति सः कथं सम्पन्नो भवति इति अग्निकामः दारुमत्नीयात् इत्यत्र बहुव्रीहिरेव तत्र न मया एतेषां प्रश्नस्य उत्तरं दीयमानमस्ति तत्र मया अग्निकामः इति यत् पदं प्रयुक्तं तत्र तत्पुरुषः इति तावदेव अग्निकामना अग्निं कामयते इति भवतु तथैव उपपदसमासः तत्र इष्टसाधनत्वम् इति प्रसङ्गात् भवता उक्तमस्ति इष्टसाधन
तत्र आचार्य इष्टसाधनत्वं विध्यर्थ इति पक्षे तत्र तु प्रवृत्तिर्न भवति इति भवद्भिः उक्तं खलु तद् इष्यते सर्वस्यापि समाधानं ते इष्टसाधनत्ववादिनः वदन्त्येव ते प्रवर्तनात्वेन इष्टसाधनत्वं तत्र न बोधितम् इति वदेयुः सत्यं तत्र साक्षात् साधनत्वं वा परम्परया साधनत्वं वा तत्र वाक्येन नावबुध्यते साक्षादेव साधनत्वज्ञानार्थमेव कुतः इति पृष्टमस्ति इति इष्टसाधनत्ववादिनां पन्थाः वर्तते तत्र आचार्यैः पृष्टरीत्या इष्टसाधनत्वं लिङ्गर्थः इति ये वदन्ति ते इदं वाक्यं कथं योजयन्ति इत्युक्तौ अग्निकामः दारुमथनीयात् सत्यं दारुमथनेन साक्षादेव अग्निर्जायते इति अजानानः कुतः इति पृच्छति तदर्थं दारुजन्यत्वाद् अग्नेः इति उत्तरं दीयते इति तत्र इष्टसाधनत्ववादिनां पक्षेण परिहारः भवति एवं तत्र वाक्यार्थः बहु प्रचलति परन्तु तत्र ग्रन्थे एवम् उल्लिखितमस्ति तत्तावन् मात्रं मया निर्दिष्टमस्ति स एव तर्हि स्वर्गसाधनमिति अस्ति चेत् यागः स्वर्गसाधनं तं विषयं त्यजन्तु भवतां विषये पृच्छामि अग्निकामः तत्र सन्ध्यावन्दनं यागः स्वर्गसाधनं तस्मात् यागं कुरु तत्र पौनरुक्तिं भवति वा पौनरुक्तिवारणं कथं क्रियते तत्र पौनरुक्तिवारणं भवद्भिः कथं कर्तुं शक्यते मीमांसके तथा न सन्ध्यावन्दनं यागः स्वर्गसाधनम् इति मम अभिप्रायः तस्मात् त्वं कुरु इति तत्र कथं तत्र व्याप्त्यनुसन्धानम् उच्यमानमस्ति उदयनाचार्यस्य पक्षे तत्र व्याप्त्यनुसन्धानं स्वीक्रियते आप्ताभिप्रायः इति पक्षे मध्ये व्याप्त्यनुसन्धानमस्ति यदि व्याप्त्यनुसन्धानं नास्ति तर्हि प्रवृत्तिर्न भवत्येव इत्येव तत्र उत्तरमस्ति लिङ्गापि प्रवृत्तिर्नास्ति केवलं शुद्धवाक्यादिति न सिद्धार्थबोधकवाक्यादिति न लिङ्गापि प्रवृत्तिर्नैव भवति सत्यं सत्यं तर्हि यागः स्वर्गसाधनमिति मदभिप्रेतं तस्मात् त्वं कुरु इति कथने त्वं कुरु इत्यस्य कोऽर्थः इति मम सत्यं सत्यं यागः इष्टसाधनं अत एव उदयनाचार्येण किञ्चित् उक्तमस्ति तत्र आचार्य उक्तमस्ति उदयनाचार्येण तत्र लिङ्गः अनेके अर्थाः तत्र उच्यन्ते प्रेरणा इत्येकोऽर्थः आज्ञा इत्येकोऽर्थः इत्यादिकमस्ति तत्र यदा कुरु इति पुनः यदा उच्यते तदा तादृश अर्थान्तरस्वीकारेण कथञ्चित् तस्य परिहारः सम्भाव्यते आज्ञादिरूपेण तस्य आज्ञा नाम केवलम् आज्ञा यदि क्रियते तर्हि सः सन्तोषेण न करोति तत् एतैः पृच्छते इष्टसाधनत्वेन मदभिप्रेतं तस्मात् कुरु इत्यत्र का गतिः इति पृच्छन्ति सत्यं इष्टापत्तिः तत्र आज्ञादिरूपार्थं स्वीकृत्य व्यवस्था करणीया इति कुर्वीत तत्र कुरु इति नास्ति खलु तत्र एते पृच्छन्ति यागः इष्टसाधनम् इत्यत्रापि तथा भवतु इत्युक्ते ते वदन्ति तत्र इष्टसामान्यसाधनत्वम् उक्तं साक्षात् परम्परया वा साधनत्वं सप्तसाधनं तस्मात् भवतु तत्र विचारः भवत्येव इष्टसाधनत्वपक्षः प्रबलः अस्त्येव तत्र बहूनां पक्षाणां निर्भरः तत्रैव अस्ति व्यासतीर्थानां प्रबलपक्षः तथा न मीमांसकानामपि केषाञ्चन पक्षाः भवत्येव खलु एवञ्च बहूनां पक्षः भवति सः तत्र उपपत्तयः अपि बह्व्यः सन्त्येव परन्तु अत्र उदयनाचार्यस्य ग्रन्थे यः अस्ति तावत् निरूपितं तावदेव
यतः ममापि इष्टसाधनत्वपक्षे यदा निर्भरः तदा नाहं तत्त्वं पक्षं निराकर्तुं प्रभवामि। किञ्चिदिव निरूपयामि। एवं द्विवारं कस्य बोधः? सत्यं। हाँ, तथा नास्त्येव, तथा नास्त्येव। आत्मनात्मानमुद्धरेदित्यस्य वाक्यबोधं स्वयं सम्पादयेदिति। वाक्यबोधं स्वयं सम्पाद्य प्रवर्तेत। वाक्यबोधसम्पादनावसरे तत्र वक्ता भवति ईश्वरः इति स्वीकृतं खलु। हाँ हाँ हाँ, सर्वत्रापि तथैव प्रवृत्तिः खलु जगति। हाँ, तथा नास्ति। राजप्रेरितः आचार्यस्तु स्वात्मानं प्रति स्वयम् उपदिश्य स्वयं प्रवर्तते इति तेषाम् अस्ति। तथा नास्त्येव, यतः वेदवाक्यादेव प्रवृत्तिः इदानीम् उद्धारस्य हेतुः। प्रवर्तना तावत् प्रथमवक्तुरेव। अन्ये राजप्रेरितः पदातिः वदति इत्युक्तौ। अत एव सः अपि आचार्यः अत्रैव अस्ति। करवाणि इत्यादि लोडुत्तमपुरुषप्रयोगस्तरे। हाँ, तत्रापि वक्तृभिप्राये इत्येव। तत्रापि सः अपि अत्र विषयः अस्ति। वक्तृभिप्रायः लिङ्गर्थः इति कुतः स्वीकरणीयम् इत्युक्ते तत्रापि इदं स्वारस्यमस्ति इति उदयनाचार्यः वर्णयति। कुतः इत्युक्तौ तत्र लिङि पुरुषत्रयं, पुरुषत्रयेपि अर्थः भवति कः इत्युक्तौ वक्तृभिप्राय एव। तत्र यदि प्रथमपुरुषप्रयोगः क्रियते तर्हि वक्तुः पुरुषस्य अभिप्रायः, मध्यमपुरुषस्थलेपि तथैव, परन्तु सम्बोध्यम् उद्दिश्य तद्वाक्यं प्रवृत्तमिति कश्चन विशेषः अस्ति तत्र। उत्तमपुरुषस्थले तु स्वस्यैव अभिप्रायः इति कृत्वा सर्वत्रापि अभिप्रायः नाम इच्छाविशेषः अनुगतः अस्ति इति कश्चन विशेषः अस्ति। इष्टसाधनत्वपक्षे तु तथा न कर्तुं शक्यते। कुर्याम् इत्यत्र सङ्कल्पः, अत्र तु इष्टसाधनत्वम् इति वैलक्षण्यं सम्पादनीयं भवति। एकस्याः एव लिङ्गः, स्त्रीलिङ्गप्रयोगः कृतः अस्ति आचार्यः, एकस्याः एव लिङ्गः प्रथमपुरुषे एकधा उत्तमपुरुषे च अपरधा इति अर्थभेदः वर्णनीयो भवति इति वैलक्षण्यं च सम्पद्यते इति उदयनाचार्यस्य आशयः अस्ति। हाँ हाँ, तदेव उदयनाचार्यपक्षे तत् अस्ति। परप्रवृत्त्यनुकूलत्वं नास्ति। वक्तृभिप्रायः इति तु अस्त्येव। वक्तृभिप्रायः इति अस्ति किल, वक्तृभिप्रायः आप्ताभिप्रायः इति। आप्तत्वादिकं तु न प्रविशति, अर्थे न प्रविशति। अनन्तरं प्रवृत्तिसमये व्याप्त्यनुसन्धाने तत्र आप्तत्वं प्रविशति, अन्यथा प्रवृत्तिर्न स्यात्। यतः तृतीयस्तबके तैरेव महता प्रबन्धेन आप्तत्वं तु अनन्तरम् अनमेयम् इति खण्डितमस्ति। हाँ, तत्र तु मम अभिप्रायः अस्ति, एतत् कुर्याम्, एतत् कर्तुम् इच्छा मम अस्ति, तत् कुतः इति प्रष्टुं के अन्ये इति प्रवृत्तिर्भवति, प्रवृत्तिसम्पादनं भवति। अत्रैव आचार्याणां मध्ये आगतः विचारः, तत् निरूपयामि। तत्र सेनापत्यादि इति आचार्यैरुक्तं खलु, सोऽपि विचारः अत्रैव प्रस्तुतः अस्ति। इदानीं वेदे वक्तृभिप्रायः इत्युक्तौ वक्तृभिप्रायस्य कुतः प्रवेशः करणीयः इति प्रश्नः। कुतः इत्युक्तौ अध्येतार एव सन्ति, अध्यापकाः इत्येव वा भवतु, अध्यापकाः ये सन्ति तेषामेव अभिप्रायस्य प्रवेशो भवतु, किम् ईश्वराङ्गीकारेण इति प्रश्नः मध्ये भवति। परन्तु अध्येतारः ये सन्ति न ते इदं वेदवाक्यं स्ववाक्यत्वेन ब्रुवते, किन्तु परवाक्यत्वेनैव। एवं सति यदि परवाक्यस्थलेपि स्वाभिप्रायस्य एव प्रवेशः तस्यैव वा बोधः इति स्यात्, तर्हि किं स्यात्? कश्चन राजा आज्ञां करोति, सः आज्ञापयति, अनन्तरं जनान् प्रति तु कश्चन सेवकः ताम् आज्ञां प्रसारयति। तत्रापि सेना तस्य सैनिकस्य अथवा अमात्यस्य वा अभिप्रायः इति ज्ञात्वा
राज्ञः आज्ञा न इति जनाः नानुतिष्ठेयुः अनुतिष्ठन्ति च राजाज्ञा इति भावनयैव तस्मात् अनुवक्तुः अभिप्रायप्रवेशः वाक्ये न भवति किन्तु वक्तुरेव परन्तु अनुवक्तुरपि पिशुनप्रेरितः यदि राजा भवति तत्र तु भ्रमात् प्रवृत्तिः तत्रापि पिशुनप्रेरितस्थलेपि राजैव प्रेरयति इति भ्रमादेव प्रवृत्तिः तत्रापि राजा प्रेरयत्येव पिशुनः तत् कार्यं करोति चेदपि अतः स्वतन्त्रप्रेरणा स्वतन्त्र इच्छा अत एव आचार्यः स्वतन्त्रप्रेरणात्व भ्रमेण तत्र प्रवृत्तिः इति मया उक्तं तावदेव पापमकारशम् इत्यादि स्थले स्वाभिप्रायः एव दृश्यते न तु द्रष्टभिप्रायः अवश्यभिप्रायः इदानीं वेदवाक्ये तत्र प्रवृत्तिः तत्र भवतु वदामि मम अग्ने इत्यादौ मम अग्ने वर्चो विहवेष्वस्तु इत्यादिषु स्थलेषु मत्शब्देन प्रयोक्तैव पुरुषः उच्यते इति खलु आचार्याणां प्रश्नः तत्र वक्तुः प्रवेशः आवश्यकः इति आचार्याणाम् आशयः खलु सत्यं सत्यं परन्तु तत्र एवं तत्र एवमस्ति गतिः एवमस्ति यतः लिङ्ना तत्र लकारः अस्ति लकारे अन्यस्य अभिप्रायः ईश्वरस्य अभिप्रायः इति नास्ति ममैव अभिप्रायः तत्र प्रविशति मम आशयः तथा न यद्वाक्यं यः प्रयुक्तवान् अन्यवाक्यं सः प्रयोगति तदानीमपि स्वाभिप्रायः अतः इदानीं धर्मं चर इति यदा मया उच्यते वेदवाक्यानुसारेण मया उच्यते चेत् मदभिप्रायः तत्र वर्तते तथा तत्र दृष्टान्ततया इदं वदामि समाधानं वदामि समाधानमेवमस्ति आचार्यः भवद्भिः वाक्यद्वयम् उपात्तं धर्मं चर इत्यत्र अन्यागतिः धर्मं चर इत्यत्र अन्यागतिः पापमकार्षम् इत्यत्र अन्यादृशी एव गतिः यतः धर्मं चर इति तु अनुवादमात्रं यतः धर्मं चर इति भगवतैव आदिष्टमस्ति तदेव अनुवदति आचार्यः शिष्यं प्रति इति कृत्वा तत्र कश्चन विशेषः नास्ति पापम् अकार्षं मनसा वाचा इत्यादौ तु अकार्षम् इति यदस्ति नास्ति तेन वाक्येन तु यः शाब्दबोधः उत्पद्यते तत्र नास्ति धर्मं चर इति वाक्येन बोद्धुः शिष्यस्य यत् सत्यं अत एव पापमकार्षमिति स्वीकृत्य वदामि अहं इदानीं समाधानम् उच्यते आचार्यः तदेव उच्यमानमस्ति इदानीं मया तत्र कुर्यात् अथवा यजेत स्वर्गकामः इति वाक्यस्य तथा पापमकार्षम् इति वाक्यस्य च वैलक्षण्यम् अस्ति किं वैलक्षण्यम् इत्युक्तौ पापमकार्षम् इत्यादि वाक्यम् एतदर्थकत्वेन अनुसन्धाय स्वयं स्वात्मानं तत्र निवेश्य प्रयुञ्ज्यात् अथवा प्रयुञ्जीत पुरुषः इति ईश्वरस्यैव वाक्यान्तरमस्ति यतः वेदे एव इदं वाक्यम् उच्चार्य एतदर्थानुसन्धानपूर्वकं जलस्वीकारादिकं वा इत्यादिकं कर्तव्यम् इति वाक्यान्तरमस्ति तदनुसारेण यथा अप्लिकेशन् इत्यादिकं स्वीक्रियते खलु तत्र मूल आज्ञापयित्रा एवं मया अङ्गीक्रियते इति लिखितमस्ति वयं तु तदेव स्वीकृत्य अधः हस्ताक्षरकरणेनैव यदि प्रदास्यामः तर्हि अस्माकमेव वाक्यं सञ्जातं तथा पापमकार्षम् इत्यादौ भवति परन्तु यजेत स्वर्गकामः इत्यत्र तु तादृशी गतिर्नास्ति यतः तद् ज्ञापकं किमपि वाक्यं नास्ति यदि तत्रापि किमपि ज्ञापकं स्यात् तर्हि अङ्गीक्रियते एव न च अस्ति तस्मात् नाङ्गीक्रियते इति मम आशयः अस्ति तत्र समापयन्तु आचार्य पंचवादनं जातम् एवञ्च एवम् आप्ताभिप्राय अर्थकत्वं वर्णितम् अत्र इन्नो बहवः विचाराः सन्ति तत्र यत्नार्थकत्वम् इत्यारब्धम् आचार्यैः मध्ये पृष्टमिति अन्ते गतं मया तत्र यत्नार्थकत्वं परित्यक्तं कर्तृधर्मस्वीकारपक्षे अपि च अनेके पक्षाः भवन्ति इच्छा इति
इच्छैव स्वीक्रियतां लिङ्गर्थः यतः तत्रैव यत्नार्थकत्वनिराकरणवेलायामेव अन्ते आगच्छति यत् इच्छयैव यत्नः भवति न त्वन्येन इति एवञ्च इच्छैव लिङ्गर्थः अस्तु इच्छया अहं करोमि एवञ्च इच्छैव लिङ्गर्थः अस्तु इति यदा प्रश्नः भवति तदा उत्तरमुच्यते उदयनाचार्यैः किमिति कर्तुरिच्छा तस्य ऐक्यं स्यात् कर्तृधर्मः इति पक्षे एव अयं प्रचलति तत्र तादृश इच्छायाः इच्छा अर्थः इति न वक्तुं शक्यते यतः तादृशी इच्छा स्वरूपसती यत्नकारणं न तु ज्ञाता ज्ञानं नावश्यकं किञ्च लिङ् श्रवणोत्तरं जायमाना सा इच्छा लिङ्गः अर्थः कथं भवति तस्मात् इच्छा नाम किं विषयिणी इच्छा इदानीं जायमानापि ज्ञायमाना इति सत्यं जायमानापि एवं तथा नास्ति जायमाना इत्येव मया उक्तमिति मन्ये लिङ् कमपि अर्थं नैव बोधयति लिङ् श्रवणमात्रेण इच्छा जायते इति तु नैव सम्भवति इति सः पक्षः अत्यन्तं हेयः इति परित्यक्तः इदानीम् एतावत्पर्यन्तम् इच्छा इति यत् स्वीकृतं सा इच्छा किं विषयिणी इत्युक्तौ यागविषयिणी इति इदानीं फलविषयिणी इच्छा इति पुनः पक्षान्तरं सोऽपि कर्तृधर्म एव इति तत्पक्षे को दोषः इत्युक्तौ फलेच्छा नाम सा पूर्वमेव अस्ति यतः लिङ् श्रवणात् प्रागेव अस्ति इति कृत्वा पूर्वं यागविषयिणी या इच्छा तत्पक्षे यः दोषः उक्तः सः अत्र नास्ति परन्तु अत्र दोषः भवति फलं नाम यागः यागविषयक इच्छया स्वर्गविषयक इच्छया यागे कथं प्रवृत्तिः भवति तस्मात् फलेच्छा स्वर्गविषयक इच्छया यागे प्रवृत्तिः कथं भवति यागविषयक यत्नस्य हेतुभूतः समानविषयकत्वाभावात् तथा नास्ति प्रवृत्तिस्तु न भवति कुतः साधनाज्ञानात् साधने खलु प्रवृत्तिरावश्यकी साधनं तु न ज्ञातम् इष्टसाधनताज्ञानं तु एतावत्पर्यन्तं न जातं किं किं न श्रुतं भवान् कुत्र अस्ति इदानीं पर्यायाणां सह प्रयोग अनुपत्ति इति प्रश्नः इदानीं नास्ति भवतु इदानीं एतावता उल्लेखं करोमि एकेनैव वाक्येन एवमेव कार्यत्वं लिङ्गर्थः कार्यत्वेन अपूर्वं लिङ्गर्थः इति पक्षाः अपि निषिध्यन्ते तत्र निषेधे एतेषु सर्वेषु पक्षेषु दोषः भवति निषेधस्थले वाक्यार्थ अनुपपत्तिः इति सः अवश्यम् उल्लेख अर्हः अंशः अस्ति निषेधस्थले कथं बोधः भवति इष्टसाधनत्वपक्षे एव अनिष्टसाधनत्वमिति बोधः भवेत् अथवा इष्टसाधनत्वाभावः इति वा बोधः भवेत् तत्र अनिष्टसाधनत्वमिति बोधार्थं तु तत्र योग्यतैव नास्ति यतः असुराः इत्यत्र तथा भवति परन्तु अत्र विग्रहादिकं तथा नास्ति इति कृत्वा कथं बोधः भवति इति तत्र दोषः उक्तः अस्ति एवं तत्र इष्टसाधनत्वाभाव अपूर्वस्थलेपि अपूर्वे शक्तिग्रह एव न सम्भवति इति दोषः उक्तः अस्ति एवं रीत्या तत्र उपायत्वमपि उपेयरूपत्वम् अपूर्वस्य उच्यते सः अपि कश्चन अपूर्वः अंशः अत्र उदयनाचार्येण स्वीकृतः अस्ति मम न इष्टम् इति निषेधस्थले वक्तुः एव मम न इष्टं सुरापानं वक्तुः मम न इष्टम् इति निषेधस्थले बोधः तथैव किञ्चिदिव निवृत्तिपरत्वमेव कथम् इत्युक्तौ यद्यपि सुरापानं बोध सुरापान निवृत्तिर्मदिष्टा एवमपि आचार्यैः वर्णितः अस्ति तत्र निवृत्ति उच्यते
निवृत्तिः कथम् इत्युक्ते निवर्तनायाम् उपयोगः भवेत् खलु वाक्यार्थस्य कथम् उपयोगः इति उदयनाचार्यैः वर्णितमस्ति। तत्र यद्यपि इदं मम इष्टसाधनं विषमिश्रान्नभोजनं मम इष्टसाधनं तथापि अस्य न तदिष्टं कुतः तत्र पुनः व्याप्त्यन्तरानुसन्धानं तस्य जायते। यत् इष्टं मम जायते विषमिश्रितभोजनेन ततोपि अधिकतर अनिष्टस्य साधनं भवति इदम् इति अनुमीयते। कुतः अस्य अनिष्टत्वात्। अनिष्टम् अन्यथा इष्टमेव स्यात्, वक्तुः इष्टमेव स्यात्। यदि मम इष्टसाधनमेव तत् न अनिष्टसाधनं तर्हि वक्तुः इष्टमेव स्यात्, वक्तुः मां प्रति आप्तत्वादिति। सर्वमपि इदं किं भवति वाक्येन किञ्चिदेव बुध्यते, अनन्तरं तु सर्वमपि व्याप्त्याद्यनुसन्धानमूलकमेव। एवञ्च व्याप्त्याद्यनुसन्धानं यस्य नास्ति सत्यं न तथा मीमांसकैः उच्यते, परन्तु अत्र ग्रन्थे मया इदानीं दृष्टमस्ति विषभक्षणं मया उक्तमस्ति आचार्य, मया उक्तं तत्र अस्ति इत्येव। तदेव आचार्य स्पष्टीकरोमि। अस्तु भो, इदानीम् एतावत् निरूप्य श्रान्ताः वर्तन्ते। एकादशी इमम् अवकाशं प्रदाय मह्यम् उपकृतवन्तः सन्ति अत्र सर्वेपि विद्वांसः। तेषां कार्तन्यम् आवेद्य इदं समापयामि। श्रीकृष्णार्पणमस्तु। तदभावावेदकप्रमाण सद्भावादिति विप्रतिपत्तिः यदा विचारयितुम् आरब्धा तदानीं तु अनुपलब्धिः एव आदौ तत्र उपस्थिता।